నమస్కారం అండి. శుభ శుక్రవారము, ధనుర్మాసము. శ్రీ లక్ష్మీ అష్టోత్తర శతనామ స్తోత్రం పఠించుకుందాము. ఓం శ్రీదేవ్యువాచ దేవదేవ మహాదేవ త్రికాలాగ్న మహేశ్వర కరుణాకర దేవేశ భక్త అనుగ్రహకారక అష్టోత్తర శతం లక్ష్మ్యా శ్రోతుమిచ్చామి తత్వతః. శ్రీ ఈశ్వరభువాచ దేవి సాధు మహాభాగే महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्यद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां परन्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्य मणिमाध्यष्टसिद्धिदं किमत्र भोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्यर्थं वक्ष्यामि समाहितमनाशृणु. अस्य श्रीलक्ष्मी अष्टोत्तर शतनामस्तोत्र महामन्त्रस्य महालक्ष्मीस्तु देवता क्षीं बीजं भुवनेश्वरी शक्तिः श्री महालक्ष्मी प्रसाद सिद्ध्यर्थे जपे विनियोगः. ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पंकजं शङ्खपद्मनिधिर्भिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्. ओं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां. वाचां पद्मलयां पद्मां शुचिस्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिमनघां हरिवल्लभाम् अशोकममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भावं पद्ममुखीं पद्मनाभप्रियं रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं बिल्वनिलयां वरारोहं यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रैणसौम्यां शुभप्रदां उपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारं समुद्रतनयां जयां नमामि मंगलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यदंशनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरं तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्ष श्रीविष्णुकुत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये. फलश्रुति विकालं यो जपेद्विद्वान् षण्मासं निजितेन्द्रियः दारिद्र्यदंशनं कृत्वा सर्वमाप्नोति यत्नतः. देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः. भृगुवारे शतं धीमां पठेत् तत्सर्वमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले. दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः. भुक्त्वा विपुलान् भोगनन्ते सायुज्यमाप्नुयात् प्रातः काले पठेत् नित्यं सर्वदुःखोपशान्तये. पठन्तु चित्तये देवीं सर्वाभरणभूषिताम्. ओम श्रीमात्रे नमः श्रीमात्रे नमः श्रीमात्रे नमः.